ॐ श्री सूर्यदेवाय नमः। श्री आदित्य स्तोत्रम्। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत्प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत्प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत्प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत्प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत्प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत्प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः, स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत्प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः, स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत्प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः, स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत्प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः, स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत्प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः, स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पञ्चमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत्प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखप्रणाशनं चैव। सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यकनकभूषणः स मे भवतु सुप्रीतः। पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः। तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः। पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः। सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः। नवमं दिनकरत्प्रोक्तं दशमं द्वादशात्मकः। एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः। दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। इति श्री आदित्यद्वादशनामस्तोत्रं सम्पूर्णम्।